रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते सौवर्णेनवरत्नखण्डरचिते पात्रे घृतं पायसम् भक्षं पञ्चविधम् पयोदधियुतं रम्भाफलं पानतम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकरे छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकरा गीतं च नृत्यं तथा

सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि यद्यत् कर्म करोमि तत्तदखिलं भूतवाराधनम् करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा क्षमस्व जय जय करुणाब्ध्ये श्रीमहादेव शम्भो ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवाय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमश्नुते तत्फलं शतधा प्रोक्तम् देव देव महादेव प्रलयो प्रलयोत्पत्तिकारकम् गृहाणार्घ्यमिमं देवं कृपां कृत्वा स्वयं भुवे नमस्तुभ्यं ब्रह्मणे मिततेजसे नमोऽस्तु ते श्रियानन्दम् तयाम गुरु मम परी नमः पार्वती पतये हर हर महादेव श्री कपालेश्वर महादेव की जय रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्षं पञ्चविधम् पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् मनसा मया विरचितं भक्त्या प्रभो स्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधायैतत्समस्तम् सङ्कल्पेन समर्पितं तव विभो आत्मा त्वं गिरिजा मतिः सहचरः प्राणः शरीरं गृहम् पूजा ते विषयोपभोगरचना समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वा कर्म करोमि तत्तदखिलं भूतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चकाराय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमश्नुते तत्फलं शतधा प्रोक्तं श्रीकपालेश्वरदर्शनाय देव, देव महादेव प्रलयोत्पत्तिकारकम् गृहाणार्घ्यमिमं देवं कृपां कृत्वामो स्वयं भुवे नमस्तुभ्यं ब्रह्मणे मिततेजसे नमोऽस्तु ते श्रियानन्दं दयां कुरु मम परे नमः पार्वतीपतये रे हर हर महा कपालेश्वर महादेव की जय यत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातीचम्पकबिल्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते कल्पितं सौवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसं भक्षं पञ्चविधं पयोदधियुतं रम्भाफलं पानकम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् मनसा मया विरचितं भक्त्या प्रभो स्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधायैतत्समस्तम् सङ्कल्पेन समर्पितं तव विभो आत्मा त्वं गिरिजा मतिः सहचरः प्राणः शरीरं गृहम् पूजा ते समाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वागिरो कर्म करोमि तत्तदखिलं भूतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत् क्षमस्व जय जय करुणाब्धे श्रीमहादेव शम्भो ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैवकाराय नमो नमः दृष्ट्वा द्वादशलिङ्गानि नरो यत्फलमश्नुते तत्फलं सतथा प्रोक्तं श्रीकपालेश्वरदर्शनात् देव, देव महादेव प्रलयोत्पत्तिकारकम् गृहाणार्घ्यमिमं देवं कृपां कृत्वा स्वयं भुवे नमस्तुभ्यं ब्रह्मणे मिततेजसे नमोऽस्तु ते श्रियानन्दं दयां कुरु मम परे नमः पार्वतीपतये हर हर श्री कपालेश्वर महादेव की जय रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरम् नानारत्नविभूषितं मृगमदाङ्कितं चन्दनम् जातिचम्पकबिल्ब्वपत्ररचितं पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृह्यता सौवर्णेनवरत्नखण्डरचिते पात्रे घृतं पायसं भक्षं पञ्चविधं पयोदधियुतं रम्भाफलं पानतम् शाकानामयुतं जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो प्रभोस्वीकरो छत्रं चामरयोर्युगं व्यजनकं चादर्शकं निर्मलम् वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधायैतत्समस्तं मया सङ्कल्पेन समर्पितं तव विभो आत्मा प्रभो गिरिजा मतिः सहचरः प्राणः शरीरं गृहम् पूजा ते समाधिस्थितिः संचारः पदयोः प्रदक्षिणविधिः स्तोत्राणि सर्वादिरो यद्यत्कर्म करोमि तत्तदखिलं भूतवाराधनं करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वापराधम् विहितमविहितं वा सर्वमेतत्क्षमस्व जय जय